अष्टपञ्चाशः सर्गः सीताप्रवत्युपलम्भः इत्युक्तः करुणं वाक्यं वानरैः त्यक्तजीवितैः सबाष्पो वानरान् गृध्रः प्रत्युवाच महास्वनः यवीयान् मम सभ्रात्रा जटायुर्नाम वानराः यमाख्यातः हतं युद्धे रावणेन बलीयसा वृद्धभावादपक्षत्वात् शृण्वन् तदपि मूर्तये न हि मे शक्तिरस्त्यद्य भ्रातुर्वैरविमोक्षणे पुरा वृत्रवधे वृस्ते स चाहं च जयेशिनौ आदित्यमुपयातौ स्वज्वलन्तं रश्मिमालिनम् आवृत्याकाशमार्गेण जवेन स्म गतो भृशं मध्यं प्राप्ते दिनकरे जटायुरवसीदति तमहं भ्रातरं दृष्ट्वा सूर्यरश्मिभिरतिर्तितं पक्षाभ्यां छादयामास स्नेहात् परमविह्वलम् निर्दग्धपक्षः पतितो विन्ध्येऽहं मानरषभाः अहमस्मिन् वसन् भ्रातुः प्रवृत्तिं नोपलक्षये जटायुषस्त्वेव मुक्तो भ्रात्रा सम्पातिना तदा युवराजो महाप्राज्ञः प्रत्युवाचाङ्गदस्तदा जटायुषो यदि भ्राता श्रुतन्ते कथितं मया आख्याहि यदि चानासि निलयन्तस्य रक्षसः अदीर्घदर्शिनं वै रावणं राक्षसाधमम् अन्तिके यदि वा दूरे यदि जानासि शंसनः ततो ब्रवीन्महातेजा ज्येष्ठो भ्राता जटायुषः आत्मानुरूपं वचनं मानरान् सम्प्रहर्षयन् निर्दग्धपक्षो गृध्रोऽहं हीनवीर्यः प्लवङ्गमाः विवान्मात्रेण तु रामस्य करिष्ये साह्यमुत्तमं जानामि वारुणान् लोकान् विष्णोस्त्रे विक्रमानपि देवासुरविमर्दान् वाप्यमृतस्य च मन्थनं रामस्य यदिदं कार्यं कर्तव्यं प्रथमं मया जरया चरितं तेजः प्राणश्च शिथिला मम तरुणी रूपसम्पन्ना सर्वाभरणभूषिता ह्रियमाणा मया दृष्टा रावणेन दुरात्मना क्रोशन्ती राम रामेति लक्ष्मणेति च भामिनी भूषणान्यपविध्यन्ति गात्राणि च विधुन्वते सूर्यप्रभेव शैलाग्रे तस्याः कौशेयमुत्तमम् आसीते राक्षसे भाति यथा वा तटिदम्बुदे तान् तु सीतामहं मन्ये रामस्य परिकीर्तनात् श्रूयतां मे कथयतो निलयन्तस्य रक्षसः पुत्रो विश्रवसः साक्षात् भ्राता वैश्रवणस्य च अध्यास्ते नगरीं लङ्कां रावणो नाम राक्षसः इदो द्वीपे समुद्रस्य सम्पूर्णे शतयोजने तस्मिन् लङ्कापुरी रम्या निर्मिता विश्वकर्मणा जाम्बूनदमयैर्द्वारैश्चित्रैः काञ्चनवेदिकैः प्राकारेणार्कवर्णेन महता सा सुमावृता तस्यां वसति वैदेही दीना कौशेयवासिनी रावणान्तःपुरे रुद्धा राक्षसीभिः समावृता जानकस्यात्मजां राज्ञस्तत्र द्रक्ष्यथ मैथिलीं लङ्कायामथ गुप्तायां सागरेण समन्ततः सम्प्राप्य सागरस्यान्तं सम्पूर्णं शतयोजनम् आसाद्य दक्षिणं तीरं ततो द्रक्ष्यथ रावणं तत्रैव त्वरिता क्षिप्रं विक्रमद्धं प्लवङ्गमाः ज्ञानेन खलु पश्यामि दृष्ट्वा प्रत्यागमिष्यथ आद्यः पन्था कुलिङ्गानां ये चान्ये धान्यजीविनः द्वितीयो बलिभोजानां ये च वृक्षफलाशिनः भासास्तृतीयं गच्छन्ति क्रौञ्चाश्च कुररैः सह श्येनाश्चतुर्थं गच्छन्ति गृध्रा गच्छन्ति पञ्चमं वीर्योपपन्नानां रूपयौवनशालिनां षष्ठस्तु पन्था हंसानां वैनतेयगतिः परा वैनतेयाच्छनो जन्म सर्वेषां वानरषभाः इहस्थोऽहं प्रपश्यामि रावणं जानकीं तथा अस्माकमपि सौपर्णं दिव्यं चक्षुर्बलं तथा तस्मादाहारवीर्येण निसर्गेण च वानराः आयोजनशतात् साग्राद्वयं पश्यामि विश्यतः अस्माकं विहिता वृत्तिः निसर्गेणेन दूरतः विहिता पादमूले तु वृत्तिश्चरणयोधिना गर्हितन्तु कृतं कर्म येन स्म पिशिताशिना प्रतिकार्यञ्च मे तस्य वैरं भ्रातुः कृतं भवेत् उपायो दृश्यतां कश्चिल्लङ्घने लावणाम्भसः अभिगम्यत वैदेहीं समृद्धार्था गमिष्यथ समुद्रं नेतुमिच्छामि भवद्भिर्वरुणालयं प्रसादस्याम्युदकं भ्रातुः स्वर्गतस्य महात्मनः ततो नीत्वा तु तन्देशं धीरं नदनदीपतेः निर्दग्धपक्षं सम्पातिं वानराः सुमहौजसः पुनस्तं प्रापयित्वा च तन्देशं पदगेश्वरं बभोवुर्वानरारिष्टाः प्रवृत्तिमुपलभ्यते इत्यार्षे श्रीमद्रामायणे वाल्मीकिये आदिकाव्ये
चतुर्विंशतिसहस्रिकायां संहितायां सीताप्रभृत्युपलम्भो नाम 58 सर्गः। जानकीकान्तस्मरणं। जय जय राम राम।